सर्वेभ्यः नमो नमः। भवतां समेषाम् अत्र संस्कृत EPG पाठशालायां सुस्वागतम् अहं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। एतावता गतेषु पाठेषु शब्दानुशासनशब्दे कः समासः, शब्दानुशासनं नाम किम्, अस्य शास्त्रस्य इदम् अन्वर्थं नाम, ततः परं शब्दलक्षणं, ततः परं व्याकरणाध्ययनस्य मुख्यप्रयोजनानि, ततः परम् आनुषङ्गिकप्रयोजनानि प्रोक्तानि, ततः परं शब्दानुशासनं कर्तव्यम् इत्युक्ते कथं कर्तव्यं, शब्दानुशासननिर्माणरीतिः कथम् इति चर्चा कृता। तत्र प्रतिपदपाठस्य अयुक्तता उक्ता। उत्सर्गापवादमुखेन शब्दानुशासनमिदं कर्तव्यं, स एव लघुभूतः उपायः इति प्रतिपादितं। ततः परं तत्सन्दर्भे प्रसङ्गवशात् अत्र अर्थः कः इति प्रश्नः आगतः, कः अर्थः, जातिर्वा व्यक्तिर्वा इति। तत्र उभयमपि अत्र व्याकरणशास्त्रे शब्दस्य अर्थो भवति। तत्र प्रमाणत्वेन जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रं प्रमाणं, व्यक्तिः अर्थः इत्यत्र स्वरूपाणाम् एकशेषे एकविभक्तौ इति सूत्रं प्रमाणम् इति निरूपितं। ततः परं तत्र शब्दः नित्यो वा कार्यो वा, पाणिनिः शब्दानां स्रष्टा उत स्मर्ता इति प्रश्ने जाते। तत्र समाधानाय वार्तिकारेण वार्तिकमवततार। सिद्धे शब्दार्थसम्बन्धे लोकतो अर्थप्रयुक्ते शास्त्रेण धर्मनियमः इति। तस्य वार्तिकस्य चतुर्धा विभागः कृतः, चतुर्णामपि खण्डानां तत्र अर्थवर्णनं कृतं। तर्हि शास्त्रस्य किं प्रयोजनमिति धर्मनियमः क्रियते, साधुशब्दैरेव अर्थः प्रत्येतव्यः न तु अपशब्दैः इत्ययं विषयः प्रतिपादितः। तदुत्तरं पाठे अस्मिन् तत्र अस्य शास्त्रस्य अप्रामाणिकत्वम् आशङ्क्यते, तस्य निराकरणं, ततः परं शब्दस्य ज्ञाने धर्मः उत प्रयोगे इत्यमुं विषयम् अधिकृत्य च अत्र प्रतिपादयामि। अत्र आशङ्का कृता, इदानीं पूर्वप्रयुक्तवाक्यस्य इदानीं क्रियमाणायाः आशङ्कायाश्च सम्बन्धः वर्तते। लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते इत्युक्तमासीत्। लोकव्यवहारात् ज्ञातुं शक्नुमः कस्मिन्नर्थे कः शब्दः प्रयुज्यते इति। अर्थज्ञानप्रयोजनाय शब्दस्य प्रयोगो भवति, स च शब्दप्रयोगः कस्य अर्थस्य बोधनाय प्रवृत्तः इति तावत् लोकव्यवहारात् ज्ञायते इत्युक्तं। तादृशस्थले शास्त्रेण धर्मनियमः क्रियते इति। लोके तावत् अपशब्देनापि अर्थावबोधः भवति, तथा साधुशब्दैश्च अर्थप्रत्ययः भवति। तर्हि साधुशब्दैरेव अर्थप्रत्यायनं कार्यम् इति नियमः कृतः। तर्हि केचन शब्दाः तादृशाः वर्तन्ते येषां लोके प्रयोगः न दृश्यते। अतः तादृशानामपि शब्दानाम् अर्थात् लोकतः अर्थप्रयुक्तशब्दप्रयोगे खलु शास्त्रेण धर्मनियमः क्रियते। तर्हि लोकव्यवहारे अदृष्टाः ये शब्दाः अर्थज्ञानप्रयोजनाय प्रयुक्ताः वर्तन्ते, तेषां शब्दानामपि अत्र अन्वाख्यानेन शास्त्रस्य अप्रामाणिकत्वं स्यादिति अत्र आशङ्का क्रियते। तदेव अत्र आशङ्का जायते यत् शब्दानुशासनस्य अस्य व्याकरणस्य प्रयोगमूलकत्वात् प्रयुक्तानाम् अन्वाख्यानं क्रियते अनेन व्याकरणेन। तर्हि के शब्दाः अत्र अन्वाख्यायन्ते? लोकव्यवहारे ये शब्दाः अर्थज्ञानप्रयोजनाय प्रयुक्ताः वर्तन्ते, तेषां शब्दानाम् अन्वाख्यानं क्रियते। तर्हि प्रयोगमूलकं भवति इदं व्याकरणशास्त्रम्। अतः लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इत्युक्तम्। एवं च लोके साधुभिः असाधुभिः च अर्थप्रत्यायनं भवति। साध्वसाधुषु प्रयुक्तेषु प्रयुक्तानां साधुशब्दानाम् अन्वाख्यानेन तेषु साधुशब्देषु धर्मः, असाधुषु शब्देषु अधर्मः इत्यनेन शास्त्रेण बोध्यते। अर्थात् लोके साधुशब्दानामपि प्रयोगः वर्तते, असाधुशब्दानामपि प्रयोगः वर्तते, परन्तु साधुशब्दान् चित्वा प्रकृतिप्रत्ययविभागपूर्वकतया तेषां साधुशब्दानाम् अन्वाख्यानेन तेषु साधुशब्देषु धर्मजनकत्वं शास्त्रेण व्यवस्थाप्यते। तर्हि तद्भिन्नाः ये अपशब्दाः वर्तन्ते, अन्वाख्यान विषयभूताः ये न भवन्ति, ते अपशब्दाः ये वर्तन्ते,
तेषाम् अन्वाख्यानं नास्ति अत्र, अतः तेषां धर्मजनकत्वं नास्ति इति शास्त्रेण बोध्यते। एवं च अप्रयुक्तानां शब्दानाम् अप्रयोगेन तेषाम् अन्वाख्यानं न स्यात्। तर्हि तात्पर्यं किं? प्रयुक्तानां शब्दानाम् अन्वाख्यानेन तेषां साधुत्वं साधुत्वात् धर्मजनकता। तर्हि अप्रयुक्तानाम् अन्वाख्यानं न क्रियते, तर्हि अन्वाख्यानं येषां न क्रियते ते असाधवः शब्दाः भवन्ति। तर्हि असाधूनां शब्दानां प्रयोगे तावत् धर्मः नोत्पद्यते, तर्हि तेषाम् अधर्मजनकत्वं स्यात्। तर्हि परन्तु तेषामपि धर्मजनकत्वम् इष्यते। तर्हि अप्रयुक्तानां शब्दानाम् अपि अन्वाख्यानेन तेषामपि साधुत्वं स्यात्, तद्वारा धर्मजनकत्वं वा स्यात् इति शास्त्रस्य अस्य अप्रामाणिकत्वम् आशङ्क्यते। असाधूनामपि शब्दानाम् अनेन अन्वाख्यानात् अस्या स्मृतेः अप्रामाण्यं स्यादित्याशङ्का। तदेवोक्तं भाष्ये। अत्र वार्तिककृता एव प्रश्नः चोदितः, अत्र अस्त्यप्रयुक्तः इति। तत्र भाष्ये उक्तं सन्ति वै शब्दाः अप्रयुक्ताः तद्यथा ऊष तेर चक्र पेच इति। किमतः यत् सन्त्यप्रयुक्ताः तेन किं तेषाम् अप्रयोगे सति का क्षतिः इति प्रश्नस्य आशयः। प्रयोगाद्धि भवान् शब्दानां साधुत्वम् अध्यवस्यति। य इदानीम् अप्रयुक्ताः नामि साधवः। प्रयुक्तानाम् अन्वाख्यानं क्रियते, अन्वाख्यानात् तेषां साधुत्वं, तर्हि अप्रयुक्ताः शब्दाः असाधवः इत्यर्थः लभ्यते अत्र। तर्हि प्रयोगाद्धि भवान् शब्दानां साधुत्वम् अध्यवस्यति। य इदानीम् अप्रयुक्ताः वर्तन्ते नामि साधवः स्युः। अस्य आक्षेप तर्हि असाधुत्वात् तेषां प्रयोगे धर्मजनकता न वक्तव्या, परन्तु तेषामपि शास्त्रेण अन्वाख्यानात् धर्मजनकत्वं स्यादित्यभिप्रायः। अस्य आक्षेपस्य असाङ्गत्यमुच्यते अत्र भाष्ये इदानीम्। इदं तावद् विप्रतिषिद्धं यदुच्यते सन्ति वै शब्दाः अप्रयुक्ताः इति। यदि सन्ति नाप्रयुक्ताः अथ अप्रयुक्ताः न सन्ति, तत्र वार्तिकारेण किमुक्तम्? अस्ति अप्रयुक्ताः, अस्ति अप्रयुक्तः इत्युक्तम्। अस्ति चेत् अप्रयुक्तः इति कथनं न युज्यते, अप्रयुक्तः इति उच्यते चेत् अस्ति इति कथनं न सङ्गच्छते। परस्परं तावद् विरुद्धम् एतद् वाक्यद्वयमपि। अस्ति चेत् अप्रयुक्तः इति वक्तुं न शक्यते, अतः अप्रयुक्तः इति कथ्यते चेत् अस्ति इति वक्तुं न शक्यते। इदं तावद् विप्रतिषिद्धं यदुच्यते सन्ति वै शब्दाः अप्रयुक्ताः इति। यदि सन्ति न अप्रयुक्ताः अथ अप्रयुक्ताः न सन्ति, सन्ति च अप्रयुक्ताश्चेति विप्रतिषिद्धम्। अतः एतद्वयमपि विरुद्धं भवति। प्रयुञ्जान एव खलु भवानाघ सन्ति वै शब्दाः अप्रयुक्ताः इति। कश्च इदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधुः स्यात्। पूर्वमेव मया उक्तं भाष्यस्य इयं शैली वर्तते, वादिप्रतिवादिनोः संवादरूपेण अत्र पङ्क्तीनां रचना वर्तते। तर्हि अत्र कथयति सन्ति चेत् अप्रयुक्ताः इति वक्तुं न शक्यते। यदि भवान् एव प्रयोगं कुर्वन् अस्ति तस्य शब्दस्य, तर्हि कथम् अप्रयुक्तत्वं तेषां शब्दानां कथ्यते? भवदपेक्षया कश्चन कः साधुः स्यात्, प्रयोगे समर्थः कः स्यात्? अतः यद्भवता उक्तम् अस्त्यप्रयुक्तः इति, एतत् तावद् अस्य आक्षेपस्य युक्तता एव नास्ति। अयम् आक्षेप एव सर्वात्मना असङ्गतः इत्यभिप्रायः। यथा घटादीनां विनाप्यर्थक्रियया सत्वं गम्यते, न एवं शब्दानां ते हि सर्वदा व्यवहाराय प्रयुज्यमानाः सन्तः सत्वेन अवसीयन्ते। घटस्य सत्वं कथं ज्ञातुं शक्यते? यदि क्रियायां ते उपयुक्ता भवन्ति तदानीमेव। परन्तु द्रव्येषु यादृशी स्थितिः तथा शब्दविषये नास्ति। शब्दस्य सत्वं प्रयोगादेव अवगम्यते। सन्ति चेत् अवश्यं प्रयुक्ताः भवन्ति, यदि अप्रयुक्ताश्चेत् ते सर्वात्मना अप्रसिद्धा शब्दा भवन्ति। अतः एवं च सत्वे प्रयोगः आवश्यकः, अप्रयोगे च सत्वमेव न स्यादिति भावः। एवं च प्रयोगात् तेषां सत्वं, तेन तेषां शब्दानाम् अन्वाख्यानात् न अस्य शास्त्रस्य अप्रामाणिकत्वम् इति। एवं च अत्र एतादृश आक्षेप असङ्गति बोधनेन शास्त्रस्य अस्य अप्रामाणिकत्वं व्यावर्त्यते। एवं च पुनरत्र आक्षेपस्य असाङ्गत्यं निरस्यते। पुनः अत्र एवम् अस्य आक्षेपस्य असाङ्गत्ये उक्ते सति पुनरस्य आक्षेपस्य असाङ्गत्यं निरस्यते। अत्र ते शब्दाः ऊष तेर चक्र पेच इत्यादयः ये सन्ति, परन्तु लोके तेषां प्रयोगो न दृश्यते। अतः प्रयुक्तानां शब्दानाम् अन्वाख्यानात् शास्त्रस्य अस्य अप्रामाणिकत्वमेव स्यादिति पर्यवस्यति। अतः अप्रयुक्तानां शब्दानाम् अन्वाख्यानात् शास्त्रस्य अस्य अप्रामाणिकत्वं स्यादिति
इत्यर्थः। ऊष तेर चक्र पेच इत्यादयः शब्दाः ये वर्तन्ते तेषां लोके प्रयोगो न दृश्यते इति तात्पर्यम्। नैतद्विप्रतिषिद्धं सन्तीति तु इति तावत् ब्रूमः। सन्ति ते शब्दाः यद् एतान् शास्त्रविदः शास्त्रेण अनुविधदते। अप्रयुक्ताः इति ब्रूमः यद् लोके अप्रयुक्ताः इति। अतः लोके एतेषां प्रयोगो न दृश्यते। एवं ऊष तेर चक्र पेच इत्यादीनां शब्दानाम् अप्रयुक्तत्वे सिद्धे तद्बाधकं वार्तिकम् उच्यते यत् अस्त्यप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात्। तर्हि तत्र समाधानमुक्तं यदप्युच्यते कश्च इदानीम् अन्यः भवज्जातीयकः पुरुषः शब्दानां प्रयोगे साधु स्यादिति न ब्रूमः अस्माभिः अप्रयुक्ताः इति, किं तर्हि लोके अप्रयुक्ताः इति। एते शब्दाः लोके न प्रयुक्ताः, मया न प्रयुक्तम् इत्ययमर्थः अत्र विवक्षितः। अपि लोके एतेषां शब्दानां प्रयोगो न दृश्यते। तर्हि अप्रयुक्तानाम् एतेषां शब्दानाम् अन्वाख्यानेन एतेषाम् अस्य शास्त्रस्य अप्रामाणिकत्वं स्यादित्यापत्तिः। पुनः अत्र आक्षेपस्य निरासः क्रियते। अत्र यः आक्षेपः कृतः शब्द व्याकरणशास्त्रस्य अस्य अप्रामाणिकत्वं स्यादिति तस्य वारणं क्रियते। अस्त्यप्रयुक्तः इति चेत् नार्थे शब्दप्रयोगात्। ऊष तेर चक्र पेच इत्यादीनां शब्दानाम् अप्रयुक्तत्वे सिद्धे तद्बाधकं वार्तिकं वार्तिककृता उक्तम्। अस्त्यप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात् इति। अनेन वार्तिकेन ऊष तेर चक्र पेश इत्यादीनां शब्दानाम् अप्रयुक्तत्वं निरस्यते। अर्थसद्भावः शब्दसद्भावे लिङ्गम्। अर्थे शब्दस्य प्रयोगो भवति, अर्थात् अर्थज्ञानप्रयोजनाय अर्थज्ञानं यथा स्यात् तदर्थं शब्दस्य प्रयोगः क्रियते। तर्हि अर्थः अस्ति चेत् तदर्थबोधकशब्दः अवश्यं भवेत्। एवं च अर्थसद्भावः शब्दसद्भावे लिङ्गम्। शब्देन विना अर्थप्रत्यायनं नोपपद्यते। च अर्थे शब्दाः प्रयुज्यन्ते, अर्थात् अर्थबोधनाय शब्दाः प्रयुज्यन्ते। एवं च पूर्वोक्त शब्द प्रतिपाद्य अर्थानां बोधनाय एतेषां शब्दानां प्रयोगश्च अस्त्येव। अतः एतेषाम् अप्रयुक्तत्वकथनं न युक्तम् इति वार्तिकस्य आशयः। तथा च एते शब्दाः सन्ति, प्रयुक्ताश्च वर्तन्ते। अतः एतादृशानां शब्दानां प्रयोगे दर्शनात् प्रयोगं वयं पश्यामः इति कारणात् एतादृशानां शब्दानाम् अन्वाख्यानेन तेषां साधुत्वं सिद्ध्यति। अतः नास्य शास्त्रस्य अप्रामाणिकत्वाशङ्का इति अनेन वार्तिकेन अस्त्यप्रयुक्तः इति चेत् नार्थे शब्दप्रयोगात् इत्यनेन वार्तिकेन उक्तं। पुनः अस्य वार्तिकस्य खण्डनरूपं वार्तिकं पुनः अत्र वार्तिककारः आक्षिपति अप्रयोगः प्रयोगान्यत्वात् इति। अप्रयोगः खल्वप्येषां शब्दानां न्याय्यः। एतेषां शब्दानां प्रयोगाभावः अस्त्येव लोके। कथम्? एतेषां शब्दानाम् अर्थप्रतिपादनाय एतद्भिन्नाः शब्दाः अत्र प्रतिपाद्यन्ते, उच्चार्यन्ते। प्रयोगान्यत्वात् अन्येषां शब्दानां प्रयोगसत्वात् इति तात्पर्यम्। यदेतेषां शब्दानाम् अर्थे अन्यान् शब्दान् प्रयुञ्जते, तद्यथा ऊष इत्यस्य स्थाने ऊष इत्यस्य शब्दस्य अर्थे क्व यूयम् उषिताः उषितशब्दः प्रयुज्यते। तेर इत्यस्य अर्थे क्व यूयं तीर्णाः इति तीर्णशब्दः प्रयुज्यते। चक्र इत्यस्य अर्थे क्व यूयं कृतवन्तः इति कृतवन्तः इति शब्दः प्रयुज्यते। पेच इत्यस्य अर्थे क्व यूयं पक्ववन्तः इति पक्ववन्तः इति शब्दः। एवं सति ऊष तेर चक्र पेच इत्येतत् शब्द प्रतिपाद्यो यो अर्थः वर्तते तदर्थबोधनाय एतेभ्यः भिन्नाः ये शब्दाः उषितशब्दः, तीर्णशब्दः, कृतवन्तशब्दः तथा पक्ववन्तः इति शब्दश्च प्रयुक्ताः दृश्यन्ते। तर्हि ऊष तेर चक्र पेच इत्यादीनां शब्दानां प्रयोगाभावः सिद्ध्यति। तर्हि अप्रयुक्तानां शब्दानाम् अन्वाख्यानेन तेषां साधुत्वं स्यादिति शास्त्रस्य अस्य अप्रामाणिकत्वं स्यात् इति पुनः सैव प्रश्नः प्रथमः आक्षिप्तप्रश्नः एव आगतः। तर्हि पुनः अस्य समाधानम् अत्र क्रियते। अप्रयुक्ते दीर्घसत्रवत् सर्वे देशान्तरे इति आभ्यां वार्तिकाभ्याम्। अप्रयुक्ते दीर्घसत्रवत् यद्यप्यप्रयुक्ताः अवश्यं दीर्घसत्रवत् लक्षणेन अनुविधेयाः इति। इदानीं केचन यागाः सन्ति, एतावत् दीर्घकालपर्यन्तम् येषाम् अनुष्ठानं भवति। दीर्घकालिकाः यागाः वर्तन्ते, तेषाम् अनुष्ठानाय महान् कालः अपेक्ष्यते। यद्यपि ते यागाः अस्मिन् काले न निर्वृत्ताः भवन्ति, तथापि सः यागः कथं कर्तव्यः इत्यादि नियमाः अवश्यं वक्तव्याः वर्तन्ते।
तद्वदेव अधुना काले अप्रयुक्ताश्चेदपि ते शब्दाः ऊष तेर चक्र पेच इत्यादयः शब्दाः शास्त्रेण एतेषाम् अनुविधानं कर्तव्यमेव। अतः तदेव अत्र भाष्यकृता उक्तं यद्यप्यप्रयुक्ताः अवश्यं दीर्घसत्रवद् लक्षणेन अनुविधेयाः तद्यथा दीर्घसत्राणि वार्षशतिकानि वार्षसहस्रिकानि च न च अद्यत्वे कश्चिद् आहरति केवलं ऋषिसम्प्रदायो धर्मः इति कृत्वा याज्ञिकाः शास्त्रेण अनुविधदते इति। एवं रीत्या एतेषां शब्दानामपि शास्त्रेण अनुविधानं कर्तव्यं। यद्यपि अधुना काले न स्युः एते शब्दाः प्रयुक्ताः स्युः, कस्मिंश्चित् काले पुराकाले ते प्रयुक्ताः एव वर्तन्ते, अधुनापि तेषां प्रयोगः सम्भवति इति कारणेन एतेषामपि शब्दानां लक्षणेन अनुविधानं कर्तव्यम्। ततः परम् अपरं वार्तिकम् उक्तम् अत्र वार्तिककृता सर्वे देशान्तरे इति। किञ्च भवता उक्तं न सन्ति इति। न सन्ति इति कथनम् अस्ति चेत् अप्रयुक्तः, अप्रयुक्तश्चेत् न सन्ति इति वक्तव्यमिति, तथा न। तत्र लिखति सर्वे देशान्तरे इति। अन्येषु देशेषु तेषां प्रयोगः दृश्यते। सर्वे खल्वप्येते शब्दाः देशान्तरेषु प्रयुज्यन्ते इति, न चैव उपलभ्यन्ते इति। तर्हि उपलब्धौ यत्नः क्रियताम्। एतेषां शब्दानाम् उपलब्ध्यर्थं यत्नः कर्तव्यः। महान् शब्दस्य प्रयोगविषयः सप्तद्वीपा वसुमती त्रयः लोकाः चत्वारो वेदाः सांगाः सहरहस्याः बहुधा भिन्नाः एकशतम् अध्वर्युशाखाः सहस्रवर्त्मा सामवेदः एकविंशतिधा बाह्वृच्यं नवधा अथर्वणो वेदः वाको वाक्यम् इतिहासः पुराणं वैद्यकम् इत्येतावान् शब्दस्य प्रयोगविषयः वर्तते। शब्दस्य प्रयोगः कुत्र कुत्र भवति? तत्र शब्दस्य प्रयोगविषयः महान्। वसुमतीयं सप्तद्वीपा वर्तते, तत्र कुत्रापि प्रयोगः एतेषां शब्दानां भवितुमर्हति। त्रयः लोकाः वर्तन्ते, चत्वारः वेदाः वर्तन्ते, ते च वेदाः सांगाः। तत्र षडङ्गानि सन्ति वेदस्य, तेषु सत्सु अङ्गेषु कुत्रापि एतेषां शब्दानां प्रयोगः सम्भवति। एकशतम् अध्वर्युशाखाः वर्तन्ते, सहस्रवर्त्मा वर्तते सामवेदः, एकविंशतिधा बाह्वृच्यं वर्तते, नवधा अथर्वणवेदो भिन्नः, वाको वाक्यम् इतिहासः वर्तते, पुराणानि 18 पुराणानि वर्तन्ते, वैद्यकम् इत्येतावान् शब्दस्य प्रयोगविषयः। तर्हि एतावत्सु प्रयोगविषयेषु सत्सु एतेषां शब्दानाम् एतेषु प्रयोगविषयेषु कुत्रापि प्रयोगः सम्भवति। अतः शब्दः अयं सर्वात्मना नास्ति अप्रयुक्तो लुप्तः इति कथनं तावदयुक्तम्। अवश्यं कुत्रापि प्रयुक्त एव स्यात्, प्रयोगस्तु अस्य कदाचित् भवितुमर्हत्येव। अतः उपलब्धौ यत्नः क्रियताम् इत्युक्तम्। एतावन्तं शब्दस्य प्रयोगविषयम् अननुनिशम्य एतावन्तं शब्दस्य प्रयोगविषयम् अश्रुत्वा सन्ति अप्रयुक्ताः इति वचनं केवलं साहसमात्रमेव। अतः सन्ति चेत् अप्रयुक्ताः इति न, सन्ति चेत् प्रयुक्ताः एव। शब्दस्य विषयः महान्, प्रयोगविषयः महान् वर्तते। अवश्यं यत्र कुत्रापि एतेषु पूर्वोक्तेषु प्रयोगविषयेषु अवश्यं स च शब्दः प्रयुक्त एव स्यात्। अतः सन्ति अप्रयुक्ताः इति कथनं सर्वात्मना साहसमात्रमेव। एतस्मिंश्च अतिमहति शब्दस्य प्रयोगविषये ते शब्दाः तत्र नियतविषयाः दृश्यन्ते। अतः एतेषां शब्दानाम् अप्रयुक्तत्वकथनं सर्वात्मना असङ्गतम्। किञ्च एते शब्दाः वेदे प्रयुक्ताः वर्तन्ते। तत्र प्रदर्शयति वेदे तद्यथा यद्वो रेवती रेवत्यन्तम् ऊष यन्मे नरश्रुत्यं ब्रह्मचक्र यत्रानश्चक्रा जरसं तनूनाम् इति। एवञ्च अत्र ऊष चक्र इत्यादीनां शब्दानां प्रयोगः दृश्यते। अतः महान् वर्तते अयं शब्दस्य प्रयोगविषयः। अतः उपलब्धौ यत्नः क्रियताम्। तर्हि भवता न श्रुतः इत्येतावता मात्रेण शब्दः अप्रयुक्तः इति कथनं सर्वात्मना असङ्गतम्। अतः सर्वेपि शब्दाः प्रयुक्ताः एतावत् अन्वाख्याताः। अन्वाख्यातत्वात् तेषां साधुत्वमस्ति। प्रयुक्तानामेव इदम् अन्वाख्यानं क्रियते। तर्हि सर्वेपि शब्दाः यावन्तः वर्तन्ते ते सर्वेपि अनेन व्याकरणेन अन्वाख्याताः वर्तन्ते। ते शब्दाः साधवः इति ग्राह्याः। अतः व्याकरणशास्त्रस्य अस्य अप्रामाणिकत्वं नास्ति इति सिद्धं। ततः परं शास्त्रस्य अस्य अप्रामाणिकत्वं निरस्तम् एतावता। इतः परं शब्दस्य ज्ञाने धर्मः उत प्रयोगे धर्मः इति विषयमधिकृत्य अत्र प्रतिपाद्यते। तत्र प्रश्नस्य विचारस्य बीजं तु इदमेव।
एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति श्रुतिवाक्यम्। अनेन श्रुतिवाक्येन सम्यक् शब्दज्ञानवतः पुरुषस्य कामधुक्त्वं बोध्यते, उत यः सुष्ठु प्रयुङ्क्ते शब्दान् तस्य स्वर्गलोके कामधुक्त्वं बोध्यते इति प्रश्नः। को भेदः अनयोः पक्षयोः इति चेत् तत् प्रतिपाद्यते अत्र। तत्र आद्यपक्षस्वीकारे शब्दस्य ज्ञाने धर्मः, शब्दज्ञाने धर्मः इति पक्षस्वीकारे दोषः वर्तते। तत्र दूषणमत्र वार्तिककृता उक्तं ज्ञाने धर्म इति चेत् तथा अधर्मः इति। ज्ञाने धर्मः इति स्वीकृते सति अधर्मः प्राप्नोति, तदेतत् प्रतिपाद्यते अनेन भाष्यवचनेन। ज्ञाने धर्म इति चेत् तथा अधर्मः प्राप्नोति। यो हि शब्दान् जानाति अपशब्दानप्यसौ जानाति। यथैव शब्दज्ञाने धर्मः एवं अपशब्दज्ञानेप्यधर्मः। अथवा भूयान् अधर्मः प्राप्नोति। भूयांसः अपशब्दाः अल्पीयांसः शब्दाः। एकैकस्य शब्दस्य बहवो अपभ्रंशाः, तद्यथा गौरित्यस्य गावी गोनी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः इति। एवं च ज्ञाने अधर्मजनकत्वात् अयं पक्षः त्याज्यः। अर्थात् यदा कश्चन एकं शब्दं जानाति, गोप्रतिपादकः शब्दः गौः इति शब्दः वर्तते इति जानाति, तर्हि गोप्रतिपादनाय गौः इति शब्दात् भिन्नाः ये शब्दाः ते सर्वेपि अपभ्रंशाः अपशब्दाः इति जानाति सः पुरुषः। तर्हि एकः साधुशब्दः ज्ञातश्चेत् तेनैव सह बहवः अपशब्दाः ज्ञाताश्च तेन पुरुषेण। तर्हि शब्दज्ञाने धर्मः इति चेत् अपशब्दज्ञाने अधर्मः इत्यर्थः आयाति। तर्हि बहवः अपशब्दाः ज्ञाताः, तदेव उक्तम् एकैकस्य शब्दस्य बहवो अपभ्रंशाः इति। गौः इति शब्दस्यैव गावी गोनी गोता गोपोतलिका एवं रीत्या अपभ्रंशाः वर्तन्ते। अतः बहूनाम् अपशब्दानां ज्ञानात् बहवः अधर्माः प्राप्नुवन्ति, महत्पापं लभ्यते इति तात्पर्यम्। अतः ज्ञाने धर्मजनकत्वम् इति पक्षस्वीकारे ज्ञाने अधर्मजनकत्वं च वर्तते इति कारणात् अयं पक्षः परित्याज्यः भवति। अतः प्रयोगे धर्मः स्वीकार्यः। शब्दानां साधुशब्दप्रयोगे सति धर्मो भवति, असाधुशब्दप्रयोगे सति अधर्मो भवति। एवं च साधुशब्दज्ञाने वा अपशब्दज्ञाने वा पुण्यपापयोः सिद्धिर्न, अपितु साधुशब्दप्रयोगे पुण्यवाप्तिः अपशब्दप्रयोगे पापप्राप्तिः इत्येवं भेदः अवगन्तव्यः अत्र पक्षे। अतः प्रयोगे धर्मः स्वीकार्यः। प्रयोगे एव धर्मः इत्यत्र प्रमाणं प्रदर्श्यते अत्र वार्तिकेन। आचारे नियमः, आचारे पुनः ऋषिः नियमं वेदयते। आचारः नाम प्रयोगे इत्यर्थः। वार्तिकं वर्तते आचारे नियमः, आचारे इत्यस्य प्रयोगे इत्यर्थः। प्रयोगे नियमः वेदः, ऋषिः वेदः प्रयोगे नियमं बोधयति। अर्थात् वेदः किं कथयति? अपशब्दप्रयोगे अधर्मः, साधुशब्दप्रयोगे धर्मः इति। कुत्र उक्तं वेदेन? ते सुराः हेलयो हेलयः इति कुर्वन्तः परा बभूवुः इति। तत्र ते सुराः हेलयो हेलयः कुर्वन्तः परा बभूवुः इत्यत्र हे अरयः इति वक्तव्ये रेप विशिष्टप्रयोगे कर्तव्ये लकार विशिष्टप्रयोगकृतः हेलयः इति लत्वप्रयोगकृतः, सः दोषः तत्र। अतः एतादृश अपशब्दप्रयोगेन ते असुराः पराजिताः परा बभूवुः इति उक्तं। तर्हि अत्र तेषां पराजयस्य कारणं किम्? अपशब्दप्रयोग एव। तर्हि अस्माद् वेदात् अयमर्थः प्रतीयते अपशब्दप्रयोगे सति पापं भवति इत्यर्थः लभ्यते। तर्हि अयं वेदमन्त्रः अथवा श्रुतिवाक्यं प्रयोगे एव नियमं बोधयति। साधुशब्दप्रयोगे धर्मः, असाधुशब्दप्रयोगे अधर्मः इति। अतः अनेन श्रुतिवाक्येन प्रयोगात् अधर्मबोधनात् धर्मोऽपि प्रयोगादेव इत्यवगम्यते। अतः ज्ञानात् धर्मः इति वेदविरुद्धम् इत्यर्थः आगतः। यतोहि अनेन वेदमन्त्रेण प्रयोगादेव धर्मः इत्यर्थोऽपि बोध्यते। एवं च प्रयोगे एव धर्मः इत्यङ्गीकर्तव्यम् इत्युक्तम्। एवं सति पुनरत्र आक्षेपः कृतः, यदि प्रयोगे धर्मः इति स्वीकुर्मश्चेत् साधुशब्दप्रयोगे धर्मवाप्तिर्भवति इति स्वीकुर्मश्चेत् तत्र वार्तिककारेण आक्षेपः कृतः प्रयोगे सर्वलोकस्य। यदि प्रयोगे धर्मः सर्वोऽपि लोकः अभ्युदयेन युज्येत, तत्र
प्रतिवादी पृच्छति कश्च इदानीं भवतो मत्सरः यदि सर्वः लोकः अभ्युदयेन युज्येत तर्हि भवतां कः क्लेशः यदि सर्वोऽपि लोकः यदि श्रेयः वाप्नोति चेत् भवतु नाम न खलु कश्चिन् मत्सरः वादी समाददाति न खलु कश्चिन् मत्सरः प्रयत्नानर्थक्यं तु भवति फलवता च नाम यत्नेन भवितव्यं न च प्रयत्नः फलाद् व्यतिरेच्यः यदि प्रयत्नेन विना फलं स्यात् तर्हि प्रयत्नवैयर्थ्यं स्याद् आपद्येत तर्हि फलाद् व्यतिरेच्यः स्यात् प्रयत्नः अतः प्रयत्नः फलव्यतिरेच्यो न कार्यः अतः तदर्थं येस्तावत् प्रयोगे धर्मस्वीकारे साधुशब्दज्ञानं विनापि यः साधुशब्दान् प्रयुङ्क्ते अयं साधुशब्दः इति ज्ञानं विनापि कश्चन यदि साधुशब्दं प्रयुङ्क्ते तर्हि सोऽपि पुण्यभाग् भवति तत्तु नेष्यते प्रयत्नं विनापि सः पुण्यभाग् जातः तत्तु अयुक्तं यतोहि अत्र फलं प्रयत्नव्यतिरिक्तो वर्तते प्रयत्नाभावेपि फलं लभ्यते अतः यत्नस्तावत् फलव्यतिरेच्यो न कार्यः अतः प्रयोगे धर्मः इति अयं पक्षः न स्वीकर्तव्यः इत्युक्ते पुनः अत्र आक्षेपः कृतः वयं द्रष्टुं शक्नुमः एतावत् कृतप्रयत्नाः तेऽपि प्रयोगे अप्रवीणाः भवन्ति एतावत् प्रयोगे प्रवीणाः भवन्ति ते अकृतप्रयत्नाश्च भवन्ति तदेव उक्तं भाष्ये ननु च ये कृतप्रयत्नाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते अतएव साधीयः अभ्युदयेन योक्ष्यन्ते इति व्यतिरेकोऽपि वैलक्ष्यते दृश्यन्ते हि कृतप्रयत्नाश्च अप्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः इति तत्र फलव्यतिरेकोऽपि स्यात् तर्हि किं कर्तव्यं प्रयोगे धर्मः इति पक्षः त्याज्यः तर्हि प्रयोगे धर्मश्चेत् सर्वोऽपि लोकः अभ्युदयेन युज्येत तर्हि प्रयत्नस्तावत् फलव्यतिरेच्य स्यात् अतः तादृशदोषवारणाय प्रयोगेऽपि धर्मः इति पक्षः त्याज्यः तर्हि किं स्वीकर्तव्यं वार्तिकारः कथयति वार्तिकेन शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन शास्त्रपूर्वकं यः शब्दान् प्रयुङ्क्ते सः अभ्युदयेन युज्यते तत्तुल्यं वेदशब्देन वेदशब्दाः अपि एवम् अभिवदन्ति योऽग्निष्टोमेन यजते यौचैनम् एवं वेद योऽग्निं नाचिकेतं चिनुते यौचैनम् एवं वेद इति अतः ज्ञानपूर्वके शब्दप्रयोगे एव धर्मः वक्तव्यः यः अग्निष्टोमम् अर्थज्ञानपूर्वकं यः अवगत्य अनुष्ठानं करोति सः धर्मभाग् भवति पुण्यभाग् भवति इति य अग्निष्टोमेन यजते यौचैनम् एवं वेद य अग्निं नाचिकेतं चिनुते यौचैनम् एवं वेद इति ग्रन्थेन वेदतः पुरुषस्य अर्थात् ज्ञातवतः पुरुषस्य ज्ञात्वा अनुष्ठानं फलाय उक्तं तथा अस्यापि शास्त्रज्ञानपूर्वकप्रयोग एव फलाय धर्माय इति एकः शब्दः सम्यक् ज्ञातः इत्यादि श्रुतिवाक्येन प्रतिपाद्यते वेदशब्दाः नियमपूर्वमधीताः अर्थज्ञानपूर्वकतया नियमपूर्वमधीता फलवन्तो भवन्ति एवं च यः शास्त्रज्ञानपूर्वकं शब्दान् प्रयुङ्क्ते सः अभ्युदयेन युज्यते एवं च ज्ञानपूर्वके शब्दप्रयोगे धर्मः इति पक्षं व्यवस्थाप्य पुनः ज्ञाने एव धर्मः इति प्रथमपक्षमेव आद्रियते अत्र एवं च एतावता अनेन वार्तिकेन शास्त्रज्ञानपूर्वक शब्दप्रयोगे धर्मः इत्युक्तं पुनः तत्र अथवा पुनरस्तु ज्ञाने एव धर्मः इति प्रथमपक्षमेव अत्र आद्रियते अत्र वार्तिकृता अथवा पुनरस्तु ज्ञाने एव धर्मः इति तर्हि प्रथमपक्षे दूषणं दत्तं ज्ञाने धर्मः इति चेत् भूयानधर्मः प्राप्नोति एकैकस्य शब्दस्य बहवो अपभ्रंशाः इति तस्य समाधानमुक्तं नैष दोषः शब्दप्रमाणका वयं यत् शब्दाः तदस्माकं प्रमाणं शब्दश्च शब्दज्ञाने धर्ममाह न अपशब्दज्ञाने अधर्मं शब्दः किं कथयति एकः शब्दः सम्यक् ज्ञातः स्वर्गे लोके कामधुग् भवति तर्हि वेदः किं कथयति शब्दज्ञाने सति धर्मवाप्तिर्भवति इत्युक्तम् अपशब्दज्ञाने अधर्मो भवति इति तु न कथयति वेदः यतः अशिष्टाप्रतिषिद्धं नैव दोषाय नाभ्युदयाय न किञ्चित् विहितं न किञ्चित् निषिद्धं कर्म वर्तते नापि तत्कर्म विहितं नापि तत्कर्म निषिद्धं यथा हिक्कितं हसितं कण्डूयितं एतत् सर्वं वर्तते हिक्कणस्य वा हसनस्य वा कण्डूयनस्य वा शास्त्रविहितत्वमपि नास्ति शास्त्रनिषिद्धत्वमपि नास्ति अतः एतेषां करणे न कश्चन दोषः न अभ्युदयः भवति अतः अपशब्दप्रयोगः न शास्त्रविहितः नापि शास्त्रनिषिद्धः अतः अथवा अपशब्दज्ञानं न शास्त्रविहितम् अथवा न शास्त्रनिषिद्धम् अतः अस्य विहितत्वाभावात् निषिद्धत्वाभावाच्च अपशब्दज्ञानस्य न तस्मिन् ज्ञाने सति अपशब्दज्ञाने उत्पन्ने सति
न कश्चन दोषः नाप्यभ्युदयः। अतः अपशब्दज्ञाने सति न किञ्चित् पुण्यं लभ्यते न वा किञ्चित् पापं लभ्यते। अतः शब्दज्ञानेन धर्मः इति चेत् अपशब्दज्ञानेन अधर्मो भवति इति कथनं तावत् न युज्यते। अतः शब्दज्ञाने धर्मः इति पक्षस्वीकारेण कश्चन दोषः। तत्र इतोपि कथयति, तत्र शब्दज्ञाने एव धर्मः पक्षं व्यवस्थापयति अपरेण समाधानेन, अथवा अभ्युपाये एव अपशब्दज्ञानं शब्दज्ञाने। यो हि अपशब्दान् जानाति शब्दानप्यसौ जानाति तदेवं ज्ञाने धर्मः इति ब्रुवतः अर्थात् आपन्नं भवति अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः, अर्थात् अपशब्दज्ञानपूर्वकशब्दज्ञानं धर्माय भवति इति। अथवा तृतीयं समाधानं कथयति, ज्ञाने एव धर्मः इत्यत्र कूपखानकवद् एतद् भविष्यति। यथा कश्चन कूपखानकः कूपं खनति, कूपं खनन् सः मलिनो भवति, मृदा पांशुभिश्च सः मलिनो भवति। यदा तस्मिन् कूपे जलं प्राप्नोति, प्राप्तं तज्जलमादाय स्वशरीरगतं मलं व्यपोहयति सः। तर्हि कूपखानकः यथा लब्धेन जलेन स्वमालिन्यं यथा अपाकरोति, तद्वदेव अपशब्दज्ञाने सत्यपि शब्दज्ञानेन अपशब्दज्ञानजन्यपापं लुप्यते। अतः शब्दज्ञाने धर्म एव अपशब्दज्ञाने अधर्मः नास्ति इति कूपखानकदृष्टान्तमादाय पुनः ज्ञाने एव धर्मः इति पक्षः साधितः। किञ्च तर्हि प्रयोगे एव धर्मः इत्यत्र वेदः अपि प्रमाणं वर्तते इत्युक्तं। तस्य का गतिः इति प्रश्ने तत् कथयति, स च आचारे नियमः प्रयोगे एव धर्मः इत्ययं विषयः याज्ञे कर्मण्येव। यदि यज्ञे यागेषु यदि अपशब्दप्रयोगः क्रियते तर्हि अधर्माय भवति, अन्यत्र अपशब्दप्रयोगे न अधर्मः। तदेव याज्ञे कर्मणि सः नियमः, अन्यत्र अनियमः। एतदेव भाष्यवचनं वर्तते। अग्रे भाष्यवचनम् एवं हि श्रूयते यर्वाणस्तर्वाणो नाम ऋषयो बभूवुः प्रत्यक्षधर्माणः परापरज्ञाः विदितवेदितव्याः अधिगतयाथातथ्याः ते तत्र भवन्तः यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणः तर्वाणः इति प्रयुञ्जते। याज्ञे कर्मणि पुनः नापभाषन्ते इति। तर्हि ते यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणः तर्वाणः इति प्रयोगं कृतवन्तः। पुनः यागे गत्वा ते यद्वानः तद्वानः इत्येव प्रयोगं कृतवन्तः। तर्हि याज्ञे कर्मण्येव अपशब्दभाषणं निषिद्धं, न तु यज्ञबहिर्भूतप्रदेशे। अथ विषयसङ्ग्रहः। अस्मिन् पाठे आचारे नियमः इत्ययं विषयः यः वेदः प्रतिपादयति अपशब्दप्रयोगे सति अधर्मः इति, सोऽपि यज्ञकर्मण्येव। अतः ज्ञाने धर्मः इति पक्षः स्वीकर्तुं शक्यते। ज्ञाने धर्मः इति पक्षस्वीकारे अपशब्दज्ञाने अधर्मः इति कथनं तावत् अयुक्तं। कूपखानकदृष्टान्तेन वा अपशब्दज्ञाने अधर्मजनकत्वं वारितं वर्तते। अतः ज्ञाने एव धर्मः इति पक्षः अत्र स्वीकार्यः। धन्यवादः।